पाकुशुं संकाशं काश्यपेयं महादुतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् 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 पाकुशुं संकाशं काश्यपेयं महादुतं तपोरिं सर्वपापघनं
प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। पाकुशुं सङ्काशं काश्यपेयं महादूतं
तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम् पाकुशं सङ्काशं काश्यपेयं महादूतं तपोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्